परमामाद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीमभयदां जाड्यान्धकारापहाम् हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहम् पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम् ॐ शान्तिः शान्तिः शान्तिः। घय प्रत्यय विधायकस्य सूत्रस्य सूत्रयोः वयं विचारं कृतवन्तः। सिद्धावस्था पन्ने धात्वर्थे वाच्ये धातुः अर्थभूतः यः भावः क्रिया वा द्विविधः वर्तते। सिद्धावस्थापन्नः भावः सिद्धावस्थापन्नः भावः साध्यावस्थापन्नश्च भावः। सिद्धावस्थापन्नः भावः इत्युक्ते तस्य विचारं वयं कृतवन्तः। यत्र लिङ्गसंख्या अन्वयोग्यत्वं वर्तते तत्र धातुः अर्थभूतः यः भावः सः सिद्धावस्थापन्नः भवति। तथा च यत्र अन्यस्याः क्रियायाः आकाङ्क्षा वर्तते तत्र यः भावः सः सिद्धावस्थापन्नः भावः भवति। अस्मिन् विषये वयं विचारं कृतवन्तः। इदानीं रञ्जरागे धातुर्वर्तते। यथा रञ्जरागे इत्यस्मात् धातोः घञ् प्रत्यये कृते सति रञ्ज् घञ् घञ् प्रत्ययस्य अकारः अवशिष्यते। घकारस्य संज्ञा केन सूत्रेण भवति? लशक्वतथिते इति सूत्रेण घकारस्य संज्ञा यकारस्य हलन्त्यम् इति सूत्रेण संज्ञा भवति। अकारः अवशिष्यते। घञ् प्रत्यये परे सति रञ्ज धातोः उपधाभूतस्य नकारस्य लोपविधानाय सूत्रम् अग्रिमं प्रवर्तते। घञ् प्रत्ययः यदा परिवर्तते तदा रञ्ज उपधाभूतः यः नकारः रञ्ज धातुः तस्य लोपविधानाय सूत्रमिदं प्रवर्तते अग्रिमम्। घञ् च भावकरणयोः घञ् सप्तमी भक्तेः एकवचनं च इति अव्ययं भावकरणयोः सप्तमी भक्तेः द्विवचनं भावश्च करणञ्च भावकरणे तयोः भावकरणयोः। घञ् प्रत्यये कस्मिन् अर्थे भवति? उत्तरं यच्छन्तु भवन्तः। घञ् प्रत्यये कस्मिन् अर्थे भवति? भावार्थे भवति। तथा च करणार्थे भवति। इतोपि कस्मिन् अर्थे भवति? भविष्यदर्थे घञ् प्रत्यय विहितः वा? कर्ता भिन्न बाकी कर्तृभिन्ने कारके इत्युक्ते कर्तृभिन्नानि यावन्ति कारकाणि तेषु अर्थेषु अपि घञ् प्रत्ययः भवति। भावार्थे च घञ् प्रत्ययः भवति। अत्र सूत्रेण उच्यते भावार्थे यः घञ् प्रत्ययः अथवा करणार्थे यः घञ् प्रत्ययः। भावार्थे यदि घञ् प्रत्ययः विहितः अथवा करणार्थे यदि घञ् प्रत्ययः विहितः तादृशे घञ् प्रत्यये परे सति रञ्ज धातोः उपधायाः नकारस्य लोपः स्यात्। पश्यन्तु, रञ्जेर्न लोपः स्यात्, रञ्ज धातोः नकारस्य लोपः स्यात्। कदा स्यात्? घञ् प्रत्यये परे सति। तथा च सामान्य घञ् प्रत्ययः अत्र न अपेक्षितः, अपि तु भावार्थकः घञ् प्रत्ययः करणार्थकः घञ् प्रत्ययः यदि वर्तते तादृशे घञ् प्रत्यये परे सति रञ्ज धातोः उपधाभूतस्य नकारस्य लोपः भवति, लोपः स्यात् इति सूत्रेण विधीयते। ज्ञातं? यथा पश्यन्तु, उदाहरणेन इतोपि स्पष्टं भवेत्। रञ्ज धातोः भावे घञ् प्रत्यये कृते सति घञ् प्रत्ययस्य अकारः अवशिष्यते। रञ्ज धातोः उपधायाः नकारस्य लोपः भवति।
रञ्ज धातोः उपधाभूतस्य नकारस्य लोपे सति किम् अवशिष्यते? रज रज्। अग्रे वर्तते घञ्, घञ् प्रत्ययस्य आकारः। अग्रे ईत् प्रत्ययः परे वर्तते, अतः अत उपधायाः इति सूत्रेण उपधायाः वृद्धिर्भवति। नकारः तु लुप्तः, इदानीम् उपधाभूतः कः वर्णः? अकार प्रकृतौ अकारः, रज् अकारः। तस्य आकारस्य वृद्धिर्भवति। केन सूत्रेण वृद्धिर्भवति? अत उपधायाः इति सूत्रेण अत्र उपधाभूतस्य आकारस्य वृद्धिर्भवति। वृद्धौ सत्यां राज। अग्रे अस्ति घञ् प्रत्ययस्य आकारः। घञ् प्रत्यये घित् वर्तते। घिति ण्यति प्रत्यये परे सति घित् प्रत्यये परे वर्तते अथवा ण्यत् प्रत्यये यदि परे भवति तदा चकार जकारयोः स्थाने कुत्व विधानाय एकं सूत्रं गतं। किं सूत्रं? चजोः कुः चजोः कुः घिण्यतोः। चजोः कुः घिण्यतोः इति सूत्रेण अत्र जकारस्य स्थाने कुत्वं भवति। जकारस्य स्थाने कवर्गादेशे सति कः वर्णः आदेशः स्यात्? गकार गकारः आदेशः भवति। जकारस्य स्थाने गकार आदेशः। राग अग्रे घञ् प्रत्ययस्य आकारः भवति राग इति प्रातिपदिकम्। प्रथमायाः एकवचने रागः। रागः इत्यस्य शब्दस्य अर्थद्वयं भवति। रञ्जनं रागः, रञ्जनं रागः। रञ्जनम् इत्युक्ते रङ्गाना, आसक्त होना, आसक्त भवनं। भावार्थे यदि भवति, भावार्थे यदा प्रत्यया भवन्ति यथा पठनं, भावार्थे ल्युट् प्रत्यय वर्तते। अस्य अर्थः किम् अस्ति? पठनं, पठना। लेखनं, दर्शनं, श्रवणं, वाचनं इति भावार्थे एते प्रत्ययाः। तथैव अत्रापि रञ्ज धातोः भावार्थे यदि घञ् प्रत्ययः तदा तस्य अर्थः भवति रञ्जनम् इत्युक्ते आसक्तिः, आसक्तभवनम् अथवा वर्णकरणं, रङ्गाना, अयमपि अर्थः भवति भावार्थे। यदि च करणार्थे तदा रागशब्दस्य अर्थः भवति येन लेपनं क्रियते, येन लेपनं क्रियते। यथा वस्त्राणां लेपनं क्रियते सन्न्यासिभिः। काषायेन रक्तं वस्त्रं, कषायेन, काषायेन कषायेन, कषाय, कषाय इत्युक्ते गेरु, गेरु जानाति न? कषायेन, कषाय द्रव्यं किमस्ति? रञ्जनसाधनं वर्तते। वस्त्राणां रञ्जनसाधनं। किं? कषायः गुणः, सः गुणः न, सः भिन्नः, रसः भिन्नः, गुणः नास्ति, सः अस्ति रसात्मकः गुणः। शुक्ल किं तत्र मधुर आम्ल लवण कटु कषाय तिक्त, षड् रसः वर्तते। अत्र रसस्य विचारः नास्ति। कषाय शब्दस्य अर्थः भवति रसविशेषः, किन्तु अत्र कषाय शब्दस्य अर्थः वर्तते एकं द्रव्यविशेषः, एकः द्रव्यविशेषः। तेन वस्त्रस्य रञ्जनं क्रियते। कषायेन किं क्रियते? वस्त्रस्य रञ्जनं। हरिद्रया वा केचन वर्तन्ते न वा जनाः, पीतवस्त्राणि धारयति, रक्तवस्त्राणि धारयन्ति। वस्त्रं मूलं तु शुक्लं वर्तते, किन्तु तत्र हरिद्रामाध्यमेन पीति कुर्वन्ति अथवा कषायमाध्यमेन रक्तीकुर्वन्ति वस्त्राणि जनाः केचन सन्न्यासिनः। तथा च केचन सर्वथा रक्तं वस्त्रं धारयन्ति। तत्र रक्तता केन आयाति? कुङ्कुमं वर्तते न वा, सिन्दूर्, तेनापि वस्त्राणां रक्तीकरणं कुर्वन्ति केचन। तानि द्रव्याणि भवन्ति रञ्जनद्रव्याणि, रञ्जनसाधनद्रव्याणि। येन किं क्रियते? रञ्जनं क्रियते, वस्त्राणां वर्णपरिवर्तनं क्रियते। तानि अपि रागशब्देन उच्यन्ते, तानि अपि रागशब्देन उच्यन्ते। कषायः रागः वर्तते। कषायः किमस्ति? रागः इत्युक्ते रञ्जनसाधनं वर्तते। रंगने का जो साधन होता है उसे राग शब्देन वक्तुं शक्यते। यतः करण
रज्जति अनेन, रज्जति अनेन अनेन इति रागः। रागः एतदपि चिन्तनीयमत्र। यदि रागः इति अयं शब्दः निष्पन्नः तर्हि अत्र विग्रहवाक्यं किम्, लौकिकविग्रहवाक्यं किम्, अलौकिकविग्रहवाक्यं किम्, अस्यापि विचारः कर्तव्यः। अन्यथा कोऽपि प्रक्षति भवतः सर्वान् यत् राग इत्यत्र कः प्रत्ययः। भवन्तः वदिष्यन्ति घञ् प्रत्ययः कस्मिन् अर्थे, करणार्थे भावार्थे वा। अत्र विग्रहवाक्यं किम्, तर्हि कीदृशं विग्रहवाक्यं, लौकिकविग्रहवाक्यं भवान् पृच्छति अलौकिकविग्रहवाक्यं वा। वदतु उभयं विग्रहवाक्यं। लौकिकविग्रहवाक्यं किम् अत्र, रञ्जयति रञ्जनं रागः, रञ्जनं रागः। रागः भावार्थे यदि घञ् प्रत्ययः जय विग्रहवाक्यं वर्तते रञ्जनम् इति रागः, जय रञ्जनम् इति रागः। रागगमनं गतिः, पठनं पाठः इति तत्र विग्रहवाक्यः वाक्यं वर्तते। जय भावार्थे यदा प्रत्ययः भवति, घञ् प्रत्ययः भवति, तदा विग्रहवाक्यं ल्युट् प्रत्ययान्तं दीयते प्रायेण। रञ्जनं रागः, रागः भवनं भावः, भावः गमनं गतिः। तीन प्रत्ययान्तं विग्रहवाक्यं, ल्युट् प्रत्ययान्तं विग्रहवाक्यम् अथवा घञ् प्रत्ययान्तं विग्रहवाक्यं। प्रायेण एते त्रयः प्रत्ययाः भावार्थे भवन्ति। के प्रत्ययाः, ल्युट् प्रत्ययः ल्युट् प्रत्ययः, तीन प्रत्ययः तीन प्रत्ययः, घञ् घञ् प्रत्ययश्च प्रत्ययः। भावार्थे। अतः यदा तीन प्रत्ययान्तस्य विग्रहवाक्यं दीयते तदा तत्र ल्युट् प्रत्ययान्तं वाक्यं वक्तव्यं। यथा गतिः इत्यत्र विग्रहवाक्यं किं, गमनं गमनम् इति गतिः। स्थितिः अत्र विग्रहवाक्यं किं, स्थानम् इति स्थितिः इति विग्रहवाक्यं भवति। इत्युक्ते तीन प्रत्ययान्तस्य विग्रहवाक्यं ल्युट् प्रत्ययान्तं दातव्यं, ल्युट् प्रत्ययान्तस्य विग्रहवाक्यं घञ् प्रत्ययान्तं तीन प्रत्ययान्तं वा दातव्यं यदि भावार्थे प्रत्ययः वर्तते चेत्। अत्र यदि भावार्थे ल्युट् प्रत्यय घञ् प्रत्ययः तर्हि विग्रहवाक्यं कीदृशं भवति, रञ्जनं रागः रागः। विग्रहवाक्यं भवति रञ्जनं रागः। रागः। यदि च करणार्थे अयं प्रत्ययः विहितः चेत् विग्रहवाक्यं कीदृशं, रञ्जनेन रज्जति अनेन। रज्जति विग्रहवाक्यं कीदृशं भवति, रज्जति रज्जति अनेन। अनेन। यथा साधनं, साधनशब्दस्य अर्थः किं भवति, साध्नोति अनेन, जय अनेन येन माध्यमेन साध्यस्य सिद्धिं करोति तद्भवति साधनं। साधनं करणं, करणम् इत्युक्ते क्रियते अनेन इति करणं करणं। करणशब्दे कः प्रत्ययः वर्तते, ल्युट् प्रत्ययः ल्युट् प्रत्ययः। कस्मात् धातुः, क्री धातु डुक्रीकरणे धातुः। धातुः। कस्मिन् अर्थे, भावार्थे न, नहीं भावार्थे तु भवत्येव, जी। किन्तु यदा वयं साधनम् इत्यस्मिन् अर्थे करणशब्दस्य प्रयोगं कुर्मः जय तदा तत्र करणशब्दे करणार्थे प्रत्ययः वर्तते। क्रियते अनेन, अनेन क्रियते तद् करणम्। येन साध्यं साध्यते अस्माभिः तद्भवति साधनं करणं, साधनं। क्रियते अनेन इति करणं करणं। तथैव रज्जति अनेन इति रञ्जनं रागः रागः, रज्जति अनेन इति रागः। रागः। यदि एतद् विग्रहवाक्यं वर्तते तर्हि कस्मिन् अर्थे अयं प्रत्ययः, भावार्थे रज्जति अनेन इति विग्रहवाक्ये करणार्थे अयं प्रत्ययः कस्मिन् अर्थे वर्तते, करणार्थे करणार्थे वर्तते। क्योंकि रगने का यदि च भावार्थे भवेत् प्रत्ययः तर्हि विग्रहवाक्यं कीदृशं, रागः इत्यत्र भावार्थे यदि घञ् प्रत्ययः जातः तर्हि विग्रहवाक्यं कीदृशं, रज्जति रागः मूर्खाः। रञ्जनम् इति रागः, रञ्जनम् इति रागः कृष्णं इति अहम् उक्तवान् न वा। हाँ यदि घञ् प्रत्ययान्तस्य विग्रहवाक्यं दातव्यं, जी। भावार्थे यदि भावार्थे घञ् वर्तते चेत् तत्र यः धातुः तस्य ल्युट् प्रत्ययान्तं रूपं चिन्तयन्तु। त्यागः अस्य विग्रहवाक्यं दातव्यं, भावार्थे वर्तते त्याग शब्दः।
तर्हि तत्र विग्रहवाक्यं त्यजनम् इति त्यागः, त्यजनम् इति त्यागः। त्यजनम् इति त्यागः, त्यागः। त्यक्तिः त्यागः। त्यागः। भाग अयं शब्दः वर्तते, भागः भावार्थे वर्तते घञ् प्रत्ययः चेत् अत्र भजनं भागः, भजनं भागः। भागः, भक्तिर्वा भागः। यदि तिन् प्रत्ययान्तेन विग्रहवाक्यं दातव्यं, ल्युट् प्रत्ययान्तेन वा विग्रहवाक्यं दातव्यं। यदा घञ् प्रत्ययान्तं किं वर्तते प्रातिपदिकं, घञ् प्रत्ययान्तः शब्दः वर्तते चेत् तस्य विग्रहवाक्यं ल्युट् प्रत्ययेन अथवा तिन् प्रत्ययेन दातव्यं। तर्हि यदि करणार्थे रागः इत्यत्र प्रत्ययः, तर्हि विग्रहवाक्यं कीदृशं भवति? करणार्थे रज्यति अनेन, रज्यति अनेन इति रागः। यदि भावार्थे भवति चेत् रञ्जनं, रञ्जनम् इति रागः इति शब्दस्य प्रयोगः मध्ये कर्तव्यः। रञ्जनम् इति रागः। भोगशब्दः वर्तते, तर्हि यदि भावार्थे भोगशब्दः निष्पन्नः चेत्, भोगार्थे भोगशब्दः कस्मात् धातोः निष्पन्नः? भुज धातोः घञ् प्रत्ययः यदा भवति शब्दः निष्पद्यते भोगः। भोगशब्दः यदि भावार्थे वर्तते, अर्थात् अत्र घञ् प्रत्यय भावार्थे जातः अस्ति, तर्हि विग्रहवाक्यं कीदृशं भवति? भुञ्जनं, भुक्तिर्भोगः, भुक्तिः भोगः, भोजनं वा भोगः, भोजनं भुक्तिः भोगः। त्रयाणां शब्दानाम् एकः एव अर्थः भवति। रोगः अयं शब्दः वर्तते, रुज रोगे धातोः निष्पन्न इति भावार्थे, तस्य विग्रहवाक्यं कीदृशं दातव्यं? रोगः इति वर्तते चेत् तत्र विग्रहवाक्यं दातव्यं रोजनम् इति रोगः, रोजनं ल्युट् प्रत्ययान्तं, रोजनम् इति रोगः। यदि भावार्थे प्रत्यय वर्तते चेत्, यदि करणार्थे भवति तर्हि भुनक्ति अनेन इति भोगः, वा भुज्यते इति भोग, कर्मार्थे यदि क्रियते चेत् भुज्यते इति भोगः। यस्य भोगः क्रियते, यस्य वयं ग्रहणं कुर्मः, सः यः पदार्थः, तस्य यदि बोधनं कर्तव्यं चेत् कर्मणि प्रत्ययः भवति। भुज्यते इति भोगः, दृश्यते इति दर्शनम्। इत्युक्ते यदि कर्म अर्थे प्रत्ययः भवति, यथा कर्मार्थे प्रत्ययस्य एकम् इतोपि उदाहरणम् अहं दत्तवान्, प्रास्यति यम् इति प्रासः, प्रास्यति यम् इति प्रासः। उदाहरणं स्मर्यते वा? ह्यः अहं दत्तवान् एतद् उदाहरणं। प्रास्यति प्रकर्षेण प्रक्षिपति यं तं प्रासः। प्रासः इत्युक्ते प्रासः कः शब्दः अस्ति? सः, दन्त्यसकारः वक्तव्यः। प्रासः, प्रासः शब्दस्य अर्थः भवति भाला। यं प्रास्यति, अप्रास्यते इति प्रासः। अस्तु, भवन्तः अग्रे एतत् सर्वं ज्ञास्यन्ति, किन्तु ततोपि चिन्तनं तु आवश्यकम्। अन्यथा अत्र करणार्थे प्रत्ययः, अत्र भावार्थे प्रत्ययः, अत्र अधिकरणार्थे प्रत्ययः, भवन्तः अधः उपरि द्रक्ष्यन्ति। तदा करणार्थे प्रत्यय इत्युक्ते किम् अस्ति, भावार्थे प्रत्यय इत्युक्ते किं वर्तते, कर्मार्थे प्रत्यय इत्युक्ते किं भवति। यथा समासशब्दः वर्तते, अत्र समासशब्दे समुपसर्गपूर्वकात् असुक्षेपणे धातोः घञ् प्रत्ययः अभवत्। कस्मिन् अर्थे तत्र घञ् प्रत्ययः? तदा केचन वदन्ति भावार्थे घञ् प्रत्ययः। तर्हि विग्रहवाक्यं भवति समसनं समासः, समसनं समासः, अनेकपदानां मिलित्वा एकपदभवनं समासः। भावार्थे प्रत्ययश्चेत्, यदि च कर्मार्थे प्रत्ययः भवति, तदा भवति समस्यते इति समासः। समस्यते इति समासः इत्युक्ते यानि पदानि एकी भवन्ति, तानि पदानि एव समासपदवाच्यानि। समस्यते, ये द्वे पदे एकत्रिते भवतः, तत् पदद्वयमेव समासः। तद् अभिन्नपदद्वयं, पूर्वं भिन्नं भिन्नं पदम् आसीत्, राज्ञः भिन्नं पदं,
पुरुषः भिन्नं पदम् किन्तु तयोः उभयोः पदयोः मिलित्वा एकपदता जाता राजपुरुष इति पदम्। तर्हि राजपुरुषः इति पदम् इत्युक्ते किम् अस्ति? राजपुरुषे एव समासः। राजपुरुषे एव किं वर्तते? समासः। समासस्य स्वरूपं शब्दात्मकमेव। समासस्य स्वरूपं शब्दात्मकमेव। तद्यद् पदद्वयं वर्तते राज्ञः पुरुषः इति पदद्वयमेव किं भवति? समासस्य स्वरूपं यदा तत् पदद्वयम् एकं भवति। पदद्वयं यदि एकरूपतां प्राप्नोति तदा तदेव समासपदवाच्यं भवति। यथा उदाहरणं गृहस्थ इत्यस्य शब्दस्य कः अर्थः भवति? दम्पति इति शब्दः वर्तते वा गृहस्थ इति शब्दः वर्तते। सामान्यरूपेण गृहे तिष्ठति इति गृहस्थः, किन्तु एतावान् अर्थः पर्याप्तः न वर्तते। गृहस्थ शब्दस्य अर्थः भवति यः पत्न्या सहितः वर्तते, यस्य विवाहः अभवत्, विवाहितः। गृहस्थ शब्दस्य अर्थः विवाहितः। यः च विवाहितः स एकः वर्तते उभौ वा? उभौ मिलित्वा तत्र विवाहितौ भवतः। यदि अयं विवाहितः इति उच्यते चेत् अस्य पत्नी अपि विवाहिता वा? भिन्नं कथं तत्र कथनं? विवाहितशब्देन एकस्य ग्रहणेन उभयोः ग्रहणं भवत्येव। तथैव समासशब्दस्य अर्थः एव भवति पदद्वयम्। कस्मिन् अर्थे अयं प्रत्ययः अस्मिन् विषये सम्यक् विचारः भवद्भिः कर्तव्यः। कृदन्तप्रकरणं यदि सम्यक् प्रकारेण अवधार्यते चेत् समासप्रकरणं सम्यक् गृहीतं भवति, अन्यथा समासप्रकरणम् उपरि उपरि एव गच्छति। प्रकरणस्य समाप्तिर्भवति किन्तु समासस्य बोधः सम्यक् न जायते। तस्य कारणं कृदन्तप्रकरणं सम्यक् न अवबुद्धं, तस्य सम्यक् प्रकारेण बोधः अपेक्षितः भवति। प्रारम्भः एव समासशब्दात् भवति। यः शब्दः कृदन्तः वर्तते, समासस्य विचारः कर्तव्यः, किन्तु समासशब्दे समासोऽपि अस्ति, कृतवृत्तिः अपि वर्तते। सम इति उपसर्गेण सह आस इति कृदन्तस्य तत्र समासः वर्तते। समासशब्दे अपि समासः, तथा च समासशब्दे एका कृतवृत्तिः अपि वर्तते, घञ् प्रत्ययः अस्ति। तस्य बोधनाय अस्माभिः सम्यक् विचारः कर्तव्यः कृदन्तप्रकरणस्य, उभयकृदन्तप्रकरणस्य। भिन्नानि उदाहरणानि दृष्ट्वा। अस्तु, रागशब्दे करणार्थे भावार्थे च प्रत्ययः। तदा एव अत्र रञ्जधातोः नकारस्य लोपः अनेन सूत्रेण विहितः। अत्र पुनः शङ्का क्रियते, अनयोः किं भावकरणयोः इति पदं दत्तं न वा सूत्रे? भावकरणयोः इति एतत् पदं किम् इत्युक्ते अस्य पदस्य किं प्रयोजनं? भावकरणयोः इत्यस्य पदस्य किं प्रयोजनम् उच्यते? यदि घञ् प्रत्ययः भावार्थे करणार्थे च न स्यात्, यदि घञ् प्रत्ययः भावार्थे करणार्थे च न स्यात्, तर्हि रञ्जधातोः उपधाभूतस्य नकारस्य लोपः न भवति। उदाहरणं रज्जति अस्मिन्, रज्जति अस्मिन्। यत्र आसक्तः भवति, कश्चन कामी वर्तते, सः यत्र आसक्तः भवति तद्वर्तते रङ्गः। रङ्गः इत्युक्ते किं भवति? नाट्यशाला। नर्तिकाः यत्र नृत्यन्ति तस्य नाम वर्तते रङ्गशाला, नाट्यशाला। ये कामिनः जनाः, युवानः वा, ते तत्र गत्वा पश्यन्ति स्म। तस्मिन् काले कलि भगवतः तावती कृपा नासीत् यत् सर्वेषां समीपमेव नाट्यशाला वर्तते। सम्प्रति यदा भवन्तः द्रष्टुमिच्छन्ति तस्मिन् काले एव अत्र सुविधा वर्तते सम्प्रति, किन्तु तस्मिन् समयपूर्वकाले तादृशी व्यवस्था नासीत्। अतः ते नाट्यप्रदर्शनाय रङ्गशालायां गच्छन्ति स्म। पुरातनकाले अस्माकं पितामहाः तेषां समये किं चित्रपटानां कालः नासीत् दर्शनाय, अतः नर्तिकाः वर्तन्ते स्म, ताः एव नृत्यं कुर्वन्ति स्म।
तस्य सर्वत्र भिन्नं भिन्नं नाम स्यात् तेषां नर्तनं यद् भवति तत् तस्य दर्शनाय जनाः 20-25 किलोमीटर् पर्यन्तं शकटयानेन गच्छन्ति स्म। कारयानं नासीत् तस्मिन् काले। रात्रौ आदिनपर्यन्तं कृषिक्षेत्रे वा अन्यत्र कुत्रचित् परिश्रमं कृत्वा ततोपि रात्रौ तद्दर्शनाय गच्छन्ति स्म। एतत् श्रुतं कदाचन। अस्माकं पितामहादयः इतोपि 70-80 वर्षेभ्यः प्राक् काले जनाः तद्दर्शनाय गच्छन्ति स्म। दर्शनाय अहमपि बहु पुरातनघटना तु नास्ति, 25 वर्षेभ्यः पूर्वमपि नृत्यं भवति स्म। तस्य आयोजनं बहु जनाः तत्र गच्छन्ति स्म दर्शनाय। अस्माकं मराठीभाषायां तस्य नाम वर्तते तमाशा। नाम किं वर्तते स्म? तमाशा। तर्हि भवतां प्रान्ते तस्य भिन्नं भिन्नं नाम स्यात्, किन्तु आसीत् तत्। राज्ञां समये तु एकः कक्षविशेष एव आसीत्, तत्र नर्तनं भवति स्म नर्तिकानां। उसको क्या बोलते हैं? तमाशा। किम्? उसी को तमाशा बोलते हैं। तमाशा इत्युक्ते तत्र सम्प्रति अपि तस्य शब्दस्य प्रयोगः क्रियते, यत्र बहु कोलाहलः भवति। क्या तमाशा चल रहा है, क्या तमाशा हो रहा है, किमर्थम् अत्र भवति बहु कोलाहलः इति। तत्र नाट्यशालायां सर्वे किं कुर्वन्ति, यदा नर्तिका नृत्यन्ति तदा एते जनाः मद्यादिकं पिबन्ति, मा पिबन्तु ततोपि किं कुर्वन्ति, सीटी इत्यादिकं वादयन्ति स्म, कोलाहलः तत्र भवति स्म। अस्तु, नाट्यशाला रज्यति अस्मिन् इति रङ्गः, अस्य शब्दस्य अर्थः वर्तते नाट्यशाला। रङ्गः इत्यस्मिन् शब्दे कस्मात् धातोः कः प्रत्ययः, कस्मिन् अर्थे प्रत्ययः? प्रश्नत्रयम्। रङ्गः अत्र कस्मात् धातोः प्रत्ययः विहितः, कश्च प्रत्ययः विहितः, कस्मिन् अर्थे प्रत्ययः विहितः? प्रश्नत्रयम्। रञ्ज धातोः प्रत्ययः विहितः। प्रथमस्य प्रश्नस्य उत्तरं कः प्रत्ययः? घञ् प्रत्ययः। द्वितीयस्य प्रश्नस्य उत्तरं कस्मिन् अर्थे प्रत्ययः? रज्यति अस्मिन्। अस्मिन् इत्युक्ते अधिकरण अर्थे अयं प्रत्ययः वर्तते। रञ्ज धातोः घञ् प्रत्ययः अधिकरण अर्थे अत्र विहितः वर्तते। भावार्थे वर्तते करणार्थे वा? न भावार्थे वर्तते न करणार्थे वर्तते। अतः रञ्ज धातोः उपधाभूतस्य नकारस्य लोपः न भवति। रञ्ज वर्तते, रञ्ज अग्रे घञ् प्रत्ययस्य आकारः। अतः अत्र किं भवति, जकारस्य स्थाने चजोः कु घिण्यतोः इति सूत्रेण कुत्वं भवति। रञ्ज जकारस्य स्थाने कुत्वेन कः वर्णः आदेशः भवति? गकारः आदेशः भवति। जकारस्य स्थाने गकारः। यदा जकारस्य स्थाने गकारः तदा उपधाभूतय नकारः आसीत्, यस्य स्थाने अनुस्वारस्य येयि परस्य वर्णः सूत्रेण इयकारः वर्णः आसीत्। पूर्वं यदा जकारः आसीत् तदा नकारस्य स्थाने कः आदेशः जातः आसीत्? रञ्ज। रञ्ज यदा जकारः गतः, जकारस्य स्थाने गकारः आगतः, तर्हि य वर्तते, सः कुत्र गच्छति? निमित्तापाय नैमित्तिकस्य अपि अपाय, तस्य पुनः नकारः भवति। तस्य च नकारस्य स्थाने अनुस्वारः भवति। नश्च पदान्तस्य जलि सूत्रेण। अनुस्वारस्य च स्थाने अनुस्वारस्य ययि परस्य वर्णः इति अनेन सूत्रेण किं क्रियते? ङकार आदेशः भवति। रङ् रङ् घञ् प्रत्ययस्य आकारं मेलयित्वा रङ्ग, कः शब्दः निष्पद्यते? रङ्ग। अस्य प्रथमा विभक्ते एकवचने रूपं भवति रङ्गः। रङ्गः अस्य शब्दस्य कः अर्थः? रज्यति अस्मिन्। रज्यति अस्मिन् इदं तु विग्रहवाक्यम्। अर्थः वर्तते नाट्यशाला। रङ्गशब्दस्य अर्थः किं भवति? नाट्यशाला इति भवति। तत्र युद्धभूमेः अपि नाम रङ्गशाला इति वदन्ति स्म पूर्वं। तथा भगवान् श्रीकृष्णचन्द्रः रङ्गशालायां प्रवेशं कृतवन्तः। तत्र कोलयापिड गजस्य
दन्तद्वयं स्वीकृत्य जय भगवान् श्रीकृष्णः बलदेवश्च कुत्र प्रवेशं कृतवन्तौ? रङ्गशाला रङ्गशालायां। रङ्गशाला इत्युक्ते यत्र कंसः उपाविष्ट आसीत्, सर्वे जनाः प्रेक्षकाः आसन्। तत्र रङ्गशाला इत्युक्ते प्रतियोगिता यत्र भवति जय किमपि, तत्र केवलं नर्तनमेव न भवति, अपि तु यथा किं वर्तते सम्प्रति क्रीडाङ्गणं वर्तते, ग्रौण्ड्, मैच् ग्रौण्ड्, जय तत्र केवलं क्रीडकाः क्रीडन्ति इति न, तत्र कदाचन कथा अपि भवितुं शक्नोति, न कुर्वन्ति जनाः तत्र। ततोपि यदि विशिष्टः वक्ता भवेत् चेत् तत्र तस्य कथाम् अपि कर्तुं शक्यते। उपवेशनाय तत्र विशिष्टा व्यवस्था वर्तते, सर्वे तत्र द्रष्टुं शक्नुवन्ति। सर्कस् जानन्ति वा भवन्तः? सर्कस् हा, तत्रापि तादृशी एव उपवेशनस्थितिः आसीत् पूर्वस्मिन् काले। जय तस्यैव तत् अनुकरणं वर्तते। क्रीडाङ्गणस्य यद् उत्पत्तिर्वर्तते तद् सर्कस्वत् एव पूर्वं। तं दृष्टवान् सर्कसं? तद् भवति शाला इति शब्दस्य को अर्थः? शाला रङ्गशाला। शाला इत्युक्ते कक्षः एव शाला वर्तते, सुदृश्यः बृहत् कक्षः भवति, यत्र प्रेक्षकाणां कृते उपवेशनाय सम्यक् स्थानं निर्मितं वर्तते योग्यतानुसारेण। तत्र आसन्दिकाः वर्तन्ते, ततोपि अपेक्षया उपरि ये जनाः विशिष्टाः तेषां कृते ततोपि भिन्ना भिन्ना व्यवस्था तत्र वर्तते। यत् एतदपि वर्तते, इदानीं काले सापि व्यवस्था समाप्तिप्राया एव। चित्रपटदर्शनाय एकः कक्षविशेषः भवति, अस्ति अत्र कुत्रचित् विशिष्टकक्षः भवति, तत्र जनाः धनं दत्त्वा उपविश्य तच्चित्रपटं पश्यन्ति। बहु न्यूनता तत्र जाता अस्ति, किन्तु मम बाल्यकाले अहं दृष्टवान्। पैठणक्षेत्रे अहं निवसामि स्म, तत्र बहून् आसन् तादृशाः शालाः, बह्व्यः आसन्, बहु जनाः तत्र गच्छन्ति स्म। किं तत्र 10 रूप्यकाणि 20 रूप्यकाणि तावदेव शुल्कं भवति स्म। सम्प्रति यत्र 500 रूप्यकाणि शुल्कं भवति, तस्मिन् काले 10 रूप्यकाणि 20 रूप्यकाणि शुल्कं भवति स्म। तत्र गत्वा जनाः पश्यन्ति स्म, तस्य विज्ञापनमपि ते कुर्वन्ति स्म। अयं चित्रपटः नूतनः आगतः, तदा दर्शनार्थिनः जनाः गच्छन्ति स्म। तत्र यादृशी स्थितिः उपवेशनस्य कृते सा एव स्थितिः वर्तते रङ्गशाला इति। तस्यापि नाम भवन्तः वक्तुं शक्नुवन्ति। सर्वथा अन्धकारः वर्तते, केवलं तत् सचित्रपटे एव दृश्यते तत्र। अहमपि गतवान् बाल्यकाले पित्रा सह। भवति केषाञ्चन जनानां बहु सह तस्मिन् विषये रुचिः वर्तते स्म पुरातनकाले। अतः अहं न किमपि जानामि स्म, बहु बालकः आसं तदा। तस्मिन् काले एकस्य चित्रपटस्य दर्शनाय मम पित्रा अहं नीतः। मम तु शुल्कमेव नासीत्, पिता च मातुलश्च उभौ गतवन्तौ, ताभ्यां सह अहम् आसं। तदा तौ एव चिन्तितवन्तौ अद्य दर्शनं कृत्वा एव चित्रपटं दृष्ट्वा गच्छामः इति। अस्तु, सः भिन्नः भिन्नः विषयः भवति। रज्जति अस्मिन् इति रङ्गः। ज्ञातवन्तः भवन्तः? रङ्गशाला अत्र कस्मिन् अर्थे प्रत्ययः? रङ्गशाला अधिकरणार्थे प्रत्ययः। अग्रे चीय चयने धातोः घय प्रत्यय विधीयते। घय प्रत्ययस्तु भवति अन्येनैव सूत्रेण, इत्युक्ते अकर्तरि च कारके संज्ञायाम् अथवा भावे इति सूत्रेण घय प्रत्यय भवति। किन्तु यदा चीय चयने धातोः एतेषु अर्थेषु घय प्रत्यय भवति, तत्र 4 अर्थाः अत्र दत्ताः सन्ति। निवास अर्थे चिति इत्युक्ते यज्ञाग्नि विशेषः, यज्ञस्य अग्निविशेषः वर्तते तस्मिन् अर्थे। शरीरार्थे उपसमाधानम् इत्युक्ते राशीकरणं, राशीकरणम् एकत्रीकरणं सञ्चयकरणम्। अस्मिन् अर्थे यदि ची चयने धातोः घय प्रत्ययः भवति चेत् ची चयने धातोः आदिभूतः यः वर्णः वर्तते, ची धातोः आदिमः कः वर्णः वर्तते? चकारः। तस्य स्थाने ककार आदेश विधानाय सूत्रमाग्रिमं प्रवर्तते। चकारस्य स्थाने ककारः भवति, इत्युक्ते की धातुर्भवति।
की धातुः अग्रे घञ् प्रत्ययः वर्तते, घञ् प्रत्यय इत् अस्ति, अतः अचोणिति इति सूत्रेण वृद्धिर्भवति। कै अ घञ् प्रत्ययस्य आकारः कै अ एचो यवायावः सूत्रेण आयादेशे सति चाय काय चाय नास्ति काय अग्रे अकारं मिलित्वा भवति काय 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 शब्दस्य अर्थः शरीरं शरीर अथवा उपसर्गेण किं भवति भिन्नाः अर्थाः अत्र भवन्ति। निवास अर्थः भवति वा यज्ञाग्निविशेष अर्थः भवति, शरीरम् अर्थः भवति, राशीकरणं वा अर्थः भवति चेत् चीचैने धातोः चकारस्य स्थाने ककार आदेश विधानाय सूत्रम् इदं वर्तते। निवासचिति शरीरोपसमाधानेष्वादेश्चकः निवासचिति शरीरोपसमाधानेष्वादेशश्चकः स्वादेशश्च नहीं स्वादेश्च कः निवासचिति शरीरोपसमाधानेषु सप्तमी विभक्तेः बहुवचनम् आदेः षष्ठी विभक्तेः एकवचनम् च इति अव्ययम् आदेः आदि शब्दस्य षष्ठी विभक्तेः एकवचने आदेः च इति अव्ययम् कः इति प्रथमा विभक्तेः एकवचनम् निवासश्च चितिश्च शरीरञ्च उपसमाधानञ्च इति निवासचिति शरीरोपसमाधानानि तेषु निवासचिति शरीरोपसमाधानेषु एतेषु अर्थेषु यदि एतेषाम् अर्थानां बोधनं कर्तव्यं चेत् चीचैने धातोः यः घञ् प्रत्ययः वर्तते तस्मिन् परे सति चकारस्य स्थाने ककारः आदेशः भवति। एषु चिनोतिर्घञ् आदेश्च ककारः सूत्रेण किम् उच्यते एतेषु अर्थेषु चीचैने धातुः घञ् प्रत्ययः स्यात् चीचैने धातुः आदिभूतस्य चकारस्य स्थाने ककार आदेशः स्यात् आदेशः ककार आदेशः भवति। अत्र सूत्रेण तु उच्यते घञ् प्रत्ययस्य अपि विधानं कृतं ततोपि घञ् प्रत्यय तु तथैव भवति अकर्तरि च कारके संज्ञायाम् इति अनेनैव सूत्रेण घञ् प्रत्ययः भवितुं शक्नोति। घञ् प्रत्ययस्य अधिकारस्तु वर्तते एव 50 सूत्रपर्यन्तं सूत्रम् अस्माकं वर्तते 21तमं सूत्रम्। विधानं तु नास्ति तावत् आवश्यकं यतः घञ् प्रत्यय तु प्रचलति एव, किन्तु ततोपि विशिष्टेषु अर्थेषु अयं घञ् प्रत्ययः एतेषु चतुर्षु अर्थेषु चीय धातुः घञ् प्रत्ययः सूत्रेण विधीयते तथा च ची धातुः चकारस्य स्थाने कवर्गादेषु ककार आदेशु अपि विधीयते। एषु चिनोतिर्घञ् एतेषु अर्थेषु ची चैने धातोः घञ् प्रत्ययः स्यात् चकारस्य स्थाने ककारः स्यात्। सूत्रे उपसमाधानम् अस्य शब्दस्य कः अर्थः उच्यते राशीकरणम्। उपसमाधानम् इत्युक्ते राशीकरणम् एकत्रीकरणं सञ्चयकरणं भवति। किं वर्तते बदरीफलानि वर्तन्ते वा अन्यान्यानि फलानि बाल्यकाले वयम् एकत्रीकुर्मः स्म न वा एकत्रीकरणं राशीकरणं सूख जाते तो खाते आम्रफलानि कदलीफलानि तु यत्र यत्र भवति तत्र अन्यानि अपि फलानि यदि अधः पतितानि सन्ति स्म तदा चोरयित्वा भवतु अन्यथा चोरणस्य आवश्यकता न भवति चेत् तथैव भवतु वयम् एकत्रीकुर्मः स्म। राशीकरणं प्रथमः कः अर्थः वर्तते निवासः अर्थः वर्तते। निवास इत्युक्ते निवासस्थानं निवासशब्दस्य अर्थः निवासस्थानं निवसति अस्मिन् इति निवासः निवासः अत्र कः धातुः कश्च प्रत्ययः निवास इत्यत्र वस धातुर्वर्तते तस्मात् घञ् प्रत्ययः कृतः। निवसति अस्मिन् इति निवासः कस्मिन् अर्थे घञ् प्रत्ययः
निवसति अस्मिन् अधिकरणार्थे अधिकरणार्थे यत्र निवासः क्रियते अस्माभिः हम्म। तद् भवति निवासः निवासः। तर्हि निवासशब्दस्य कः अर्थः भवति अत्र गृहं हम्म। निवासशब्दस्य अर्थः भवति ग्रामः हम्म। यत्र वयं निवसामः तस्मिन् अर्थे नि उपसर्गपूर्वकात् ची चयने धातोः प्रकृतेन सूत्रेण घञ् प्रत्यय विधीयते स्थितिर्वर्तते नि ची घञ् घञ् प्रत्ययस्य आकारः तथा च प्रकृतेनैव सूत्रेण ची धातोः चकारस्य स्थाने ककार ककारादेशः भवति तर्हि स्थितिर्भवति नि की अ नि की अ अ इत्युक्ते घञ् सप्रत्यय इत् वर्तते अतः अचोञ् इति सूत्रेण वृद्धिर्भवति वृद्धौ सत्यां कै नि कै अ तदनन्तरं किं सूत्रं प्रवर्तते एचो यवायावः सूत्रेण आयादेशे सति निकाय अप्रत्ययं मेलयित्वा भवति निकाय निकाय प्रथमा विभक्ते एकवचने निकायः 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 इत्युक्ते गृहं निवसति अस्मिन् इति निकायः भवतः निकायः कुत्र वर्तते निकायः गृहं कुत्र अस्ति निकाय शब्दस्य अर्थः गृहं तथा च द्वितीयः अर्थः कः वर्तते सूत्रे चितिः कः अर्थः वर्तते चितिः चितिः इत्युक्ते यज्ञस्य अग्निः वर्तते आकाय इति उदाहरणं वर्तते तत्र यज्ञस्य अग्निः वा यत्र अग्नेः चयनं क्रियते यज्ञसमये यत्र अग्नेः चयनं क्रियते तद् स्थानं वर्तते आकायम् आकायम् आङ्गुपसर्गपूर्वकात् ची चयने धातोः घञ् प्रत्यये कृते सति शब्दः भवति आकाय कः शब्दः आकाय इत्युक्ते यत्र यज्ञाग्नेः चयनं क्रियते यज्ञस्य अग्निः यत्र प्रज्वाल्यते तत् स्थानं भवति आकाय तस्मिन् अर्थे यदि प्रत्ययः कृतः तर्हि ची धातोः चकारस्य स्थाने ककार आदेशः भवति तत्र आकायः अग्नेः अपि भिन्नानि भिन्नानि नामानि भवन्ति श्मशानभूमौ यः अग्निः वर्तते स भिन्नः वर्तते यज्ञस्थले यः अग्निः वर्तते स भिन्नः वर्तते यज्ञस्थले यः अग्निः सः पवित्रः अग्निः वर्तते तेन वायुमण्डलं पवित्रं भवति यद्यपि धूम्रम् अत्र प्रवर्तते ततोपि तेन वातावरणे अशुद्धिर्न भवति अपि तु शुद्धिः जायते श्मशानभूमौ यः अग्निः सः अग्निः अपवित्र अग्निः वर्तते प्रेतसम्बन्धी सः अग्निः तेन सः अग्निः पवित्र न मन्यते यदि तस्य सुगन्धः आयाति वा दुर्गन्धः आयाति वा वयं तस्य समीपात् कुत्रचित् गच्छामः चेत् सचैलस्नानं कर्तव्यं भवति न वा आकाय इत्युक्ते आचीयन्ते अस्मिन् इष्टकाः वस्तुतः अग्निः एव अग्निस्थानं नास्ति यस्मिन् किं क्रियते इष्टकानां चयनं क्रियते यस्मिन् स्थले इष्टकानां चयनं क्रियते अस्तु अग्निस्थलविशेषः एव अधिकरण अर्थे एव अत्र प्रत्ययः द्रष्टव्यः आकायम् अग्निं चिन्वीत इति वर्तते आकाय नामकः यः अग्निः तस्य चयनं कुर्यात् इति अग्नेः चयनस्यापि विधिविशेषः वर्तते तेन विधिना अग्नेः प्रज्वालनं क्रियते एतत् नास्ति यत् मृत्तैलं तत्र प्रक्षिप्य पुनः किम् अग्निपेटिकया तस्य प्रज्वालनं तद् न भवति अग्नेः प्रज्वालनस्य विशिष्टा पद्धतिः वर्तते स्म किं तत्र पद्धतित्रयं शास्त्रे उच्यते अरणिमन्थनं काष्ठद्वयस्य घर्षणेन अग्निः प्रकटीक्रियते स्म मन्त्रेण अग्नेः प्रज्वालनं क्रियते स्म तथा च मणिकिरणसंयोगः मणिः विशिष्टमणिः वर्तते तस्य किरणाः यदि वयं तत्र स्थापयामः तर्हि तत्र अग्निः प्रकटीभवति भवन्तः दृष्टवन्तः वा
उपनेत्रे वर्तते यः तत् काचविशेषः तेनापि एतद् यत् पत्रं वर्तते तस्य उपरि यदि वयं धारयामः तदा किं भवति एतत् पत्रं यद् वर्तते तस्मिन् अग्निप्रकटः भवति प्रकटीभवति भवति अरणिमन्थनसंयोग मणिकिरणसंयोग तथा च तृतीयं ऐसा होता वर्तते है गुरुजी? तृणफुत्कारसंयोगः उससे होता है कि आग लग जाती है? हाँ हाँ अहमपि दृष्टवान् तस्य नाम वर्तते काचविशेषस्य तद् यदि तस्य उपरि वयं धारयामः तर्हि तस्य किरणानि एकत्रितानि भवन्ति एकत्रितानि भूत्वा तत्र अग्निः प्रज्वलितः भवति अग्निः प्रज्वलितः भवति भवान् दृष्टवान् अस्ति वा अरे जो नहीं होता विशिष्ट उसमें गोल लेंस होते लेंस हाँ, हाँ, लेंस तथैव। होते तत् मणिकिरण मणेः किरणविशेषः तेनापि अग्नेः प्रज्वालनं भवति आकाय अग्निः तस्य यज्ञाग्निविशेषस्य नाम वर्तते आकाय तत्र चीय धातोः घञ् प्रत्ययः चकारस्य स्थाने ककारादेशः अभवत् जी तृतीयः कः अर्थः वर्तते शरीरो शरीर अर्थः शरीरार्थे जी ची चयने धातोः घञ् प्रत्यये कृते सति रूप शब्दः निष्पद्यते काय काय प्रथमा विभक्तौ एकवचने भवति कायः कायः अस्य कः अर्थः वर्तते शरीरं शरीरं कायः शब्दस्य अर्थः शरीरं शरीरं भवति पश्यन्तु काय इत्यस्मिन् शब्दे कः प्रत्ययः घञ् प्रत्ययः घञ् प्रत्ययः कस्मिन् अर्थे प्रत्ययः अधिकरणार्थे अधिकरण अर्थे प्रत्ययः अधिकरणार्थे प्रत्ययः तर्हि विग्रहवाक्यं कथं कायस्य काय काय शब्दे विग्रहवाक्यं कीदृशं भवति कायस्मिन् अस्ति शरीरं पञ्चक्रमाङ्कस्य टिप्पण्यां विग्रहवाक्यं दत्तं भवन्तः विग्रहवाक्यं यत् अधिकरणे इति उक्तवन्तः तदपि तुक्कया उक्तवन्तः शरीरम् इति किं तत्र संस्कृतशब्दवत् विभक्तियोजनेन भवति संस्कृतशब्दः चीयते अस्मिन् अस्थ्यादिकम् असौ कायः अस्मिन् अस्थ्यादिकं चीयते अस्थि अस्थि इत्युक्ते हड्डी जी अस्थि मज्जा सप्तधातवः सन्ति रक्तः रेतः तदनन्तरं रसः इति एतानि यानि सप्तद्रव्याणि वा सप्तधातवः जी तेषां यत्र चयनं क्रियते ते सप्तधातवः यत्र चयनं निवसन्ति तिष्ठन्ति जी तत् शरीरं वर्तते कायः शरीर इत्युक्ते किं भवति शरीर अस्य अर्थः भवति अस्थि मांस मज्जा रक्तः रेतः एतेषां सर्वेषां समूहः एव भवति शरीरं यथा वृक्ष इत्युक्ते किं वर्तते शाखाः पत्राणि तदनन्तरं मध्ये मध्ये यानि रसः इत्यादिकं यद् वर्तते तेषां सर्वेषां समूहः तस्य नाम वर्तते वृक्षः वृक्षः तथैव शरीरम् अस्य अर्थः भवति अनेकेषाम् अत्र समुदायः वर्तते अस्थीनि वर्तन्ते चर्माणि सन्ति केशाः वर्तन्ते तथैव अन्तः मांसं वर्तते मज्जा वर्तते रक्तः वर्तते रसः वर्तते नाड्यः सन्ति एतेषां सर्वेषां समूहः यत्र तदेव भवति कायः तद्भवति शरीरं ज्ञातम् एतेषां सर्वेषां समूहः यत्र तत् शरीरं सः कायः चीयते अस्मिन् अस्थ्यादिकमिति कायः चीयते एकत्रीक्रियते अस्थ्यादिकं यस्मिन् सः भवति कायः काय इत्युक्ते शरीरं सर्वेषां समूहः वर्तते अत्र शरीरे चतुर्थः अर्थः कः उपसमाधानम् उपसमाधानम् इत्युक्ते राशीकरणं तस्मिन् अर्थे अपि चीय धातो घञ् प्रत्यये भवति नि उपसर्गपूर्वकात् चीय धातोः भावार्थे घञ् प्रत्यये कृते सति भवति निकाय शब्दः कः भवति निकाय गोमयस्य निकायः गोमय निकाय निकाय शब्दस्य अर्थः भवति सञ्चयनम् एकत्रीकरणं राशीकरणं भावार्थे अत्र प्रत्ययः गोमयस्य राशीकरणं गोमयस्य निधिः गोमयस्य समूहः ढेर भवति गोमय निकायः ढेर गोबर का जो ढेर
तस्य कृते संस्कृतभाषायां शब्दः वर्तते गोमयनिकायः अभवत्। उपसमाधानम् अस्य उदाहरणं गोमयनिकायः यातः। जी चलामः अग्रे। एरच् एरच् एः पञ्चमी विभक्तेः एकवचनम् एकवचनम् अच् इति प्रथमा विभक्ते एकवचनम्। एकवचनम् एः अत्र का विभक्तिः? अत्र किं प्रातिपदिकम्? ई प्रातिपदिक इकार प्रातिपदिकं वर्तते। जी धातु अधिकारः वर्तते, तेन तदन्तविधिर्भवति। येन विधिस् तदन्तस्य अर्थः वर्तते ई वर्णान्तात् धातोः अच् स्यात्। ई वर्णान्तात् धातोः अच् प्रत्ययः स्यात्। यथा ची धातुर्वर्तते, जी अस्मात् धातोः कः प्रत्ययः भवति? घञ् अच् प्रत्यय प्रत्ययः भवति। जी पूर्वं कः प्रत्ययः प्राप्तः? घञ् प्रत्यय घञ् प्रत्ययः प्राप्तः। जी अतः एतद् ज्ञातव्यं जी यत् ची चयने धातोः ये चत्वारः अर्थाः उपरितने सूत्रे लिखिताः जी तेषु एव अर्थेषु घञ् प्रत्ययः भवति। ची धातुः शरीरार्थे घञ् प्रत्ययः भवति, उपसमाधानार्थे घञ् प्रत्ययः भवति, निवास निवासार्थे घञ् प्रत्ययः भवति, यज्ञाग्निविशेषार्थे घञ् प्रत्ययः भवति। अन्येषु अर्थेषु ची धातु घञ् प्रत्ययः न भवति, अपि तु अच् प्रत्यय अच् प्रत्ययः भवति। भावार्थे अच् प्रत्यय सञ्चयः। यदि ची धातुः घञ् प्रत्ययः स्यात् तदा शब्दः भवेत् सञ्चायः। संचायः वृद्धिर्भूत्वा जी सञ्चायः, किन्तु सञ्चायः शब्दः न भवति, सञ्चयः। यतः अत्र भावार्थे घञ् प्रत्ययः न भवति, तस्य अपवादभूतः अच् प्रत्ययः अत्र विहितः। घञ् प्रत्ययस्तु सर्वेभ्यः धातुभ्यः विहितः। अच् प्रत्ययः ई वर्णान्तात् एव धातुः विहितः। जी। अतः अच् प्रत्ययः अपवादः वर्तते। कस्य? घञ् प्रत्ययस्य घञ् प्रत्ययस्य। घञ् प्रत्ययस्य अपवादः। तथा च अयम् अच् प्रत्ययः यः अपवादः वर्तते स स्वरूप अपवाद प्रत्ययः असरूप अपवाद प्रत्ययः वा? अशरूप अपवाद असरूप स्वरूप अपवाद प्रत्ययः वर्तते। को घञ् प्रत्ययस्य कः अवशिष्यते? किम् अकारः। अवशिष्यते? अकारः। अच् प्रत्ययस्य किम् अवशिष्यते? अकारः। उभयोः स्वरूपं समानं वर्तते। जी अच् प्रत्ययस्य स्वरूपं घञ् प्रत्ययस्य स्वरूपं समानम्। अतः अच् प्रत्ययः अपवादः वर्तते। कीदृश अपवादः? नित्य अपवाद स्वरूप अपवादः असरूप अपवादः। स्वरूप अपवाद समान रूपवान् समानरूप- एतादृश अपवादः वर्तते। अतः अयम् उत्सर्गस्य नित्यं बाधं करोति। सूत्रं किं वर्तते? वासरूपो वासरूपो स्त्रियाम् स्त्रियाम्। इति। अतः अत्र अच् एव भवति। ची धातोः अच् प्रत्यये कृते सति ची अ स्थितिर्वर्तते ची अ। अप्रत्यये परे सति सार्वधातुकार्धातुकयोः सूत्रेण गुणः भवति चे। एचो यवायावः अयादेशे सति चय चय अकार मेलयित्वा भवति चय। प्रथमायाः एकवचने चयः चयः। अत्र विग्रहवाक्यं वर्तते चयनं चयः, एकत्रीकरणं चयनं चयः। यद्यपि तत्र उपसमाधानम् इति लिखितं किन्तु राशीकरणं मूर्तद्रव्याणामेव भवति, सर्वत्र न भवति राशीकरणं। राशीकरणे अर्थे गोमय निकायः इति शब्दः उक्तः तत्र, किन्तु सर्वत्र वयं निकाय शब्दस्य प्रयोगं न कुर्मः। एकत्रीकरणे अर्थे अपि बहुषु स्थलेषु वयं चय इति शब्दस्य प्रयोग सञ्चयं धनसञ्चय इति। समूह इति हाँ? वक्तुं किं? समूह समूह समूहः भावार्थ इत्युक्ते चयनं समूहकरणमेव भवति। समूहकरणम् इत्यस्मिन् अर्थे तु कुत्वं स्यात्। ची धातु चकारस्य स्थाने कुत्वं ककारः स्यात्, किन्तु न भवति। सञ्चयः, धनसञ्चयः, ज्ञानसञ्चयः। ज्ञानसञ्चये तत्र भवतु नाम तत्र राशीकरणं नास्ति, ज्ञानं मूर्तः न वर्तते, किन्तु धनं मूर्तम् अस्ति न वा? अस्ति। धन इत्युक्ते यदि वयं नोटा यत् वर्तते सहस्ररूप्यकस्य वा किं तत्र वर्तते 500 रूप्यकाणां, तद् यदि धनम् इति शब्देन वयं मन्यामहे वा पशवः धनम् इति शब्देन वदामः चेत् तेषां राशीकरणं तु निकायशब्देनैव वदेत्, वक्तव्यं।
ततोपि सञ्चय शब्दस्य अर्थः भवति सञ्चय। अत्र कः प्रत्ययः? संचय इत्यत्र कः प्रत्ययः? घञ् प्रत्यय अच प्रत्यय। संचय आच प्रत्ययः वर्तते। चयः इति लिखितं केवलम् उपसर्गः वर्तते सम्। संचय सञ्चयः चयः चयनं चयः। इसी तरह ये जी धातु है पूरी। अग्रे जी धातुर्वर्तते। जी धातोः अच् प्रत्यये कृते सति भवति जयः। जयनं जयः विजयः भवति सञ्जयः भवति। जो जय बोलते हैं तो ऐसे ही बनता है। जय हे प्रभु रामचंद्र भगवान की जय। जय। जय हो जय हो जय हो अयम् अर्थः। हम्म, भवान् जयतु त्वं विजयी भव इति। इसका अर्थ ये होता है। भगवन्तं वयम् आशीर्वादं भगवते आशीर्वादं यच्छामः इति तु इससे न मतलब ये जय जो है सदिच्छां प्रकटीकुर्मः। इससे जय हो। अच प्रत्यय हुआ है यही है। आच प्रत्यय वर्तते जय इत्यस्मिन् शब्दे। रीदोरप रीदोरप रीदोः पंचमी विभक्ति एकवचनम् अप इति प्रथमा विभक्तेः एकवचनम्। रीत रीदोः रीत च उश्च अनयोः समाहारः रीदु। रीदु। रीदु पंचमी विभक्तेः एकवचने भवति रीदोः। समाहारद्वन्द्वः वर्तते समासः, किन्तु पुल्लिङ्गे अस्य प्रयोगः कृतः छान्दसं वर्तते। पुल्लिङ्गे समाहारद्वन्द्वे नपुंसकलिङ्गं भवति। यदि च नपुंसकलिङ्गं स्यात् तदा रीदोः इति न भवेत्, ऋदुनः। किं भवेत्? ऋदुनः वारिणः मधुनः। किन्तु तत् पुल्लिङ्ग प्रयोग छान्दसः अस्ति। ज्ञातमेतत्? रीदोः इत्युक्ते रीवर्णान्तात् धातोः, दीर्घरीकारान्तात् धातोः, उकारान्ताच्च धातोः। उकारान्ताः धातवः ह्रस्वोकारान्ताः भवन्तु दीर्घ उकारान्ताः वा, तेभ्यः धातुभ्यः अपप्रत्ययः सूत्रेण विधीयते। रीवर्णान्तात् उवर्णान्ताच्च अप। रीवर्णान्तात् धातोः और उवर दीर्घरीवर्णान्तात् धातोः, उवर्णान्ताच्च धातोः अप स्यात्, अपप्रत्ययः। उदाहरणं क्री विक्षेपे धातुर्वर्तते किरति। तुदादिगणस्य धातुः अस्मात् धातोः किं भवति? भावादि अर्थेषु अपप्रत्ययः भवति। अपप्रत्यये सति अपप्रत्ययस्य अकारः अवशिष्यते। क्री धातुः तदा गुणः भवति। गुणे सति कर् अकारं मेलयित्वा कर, सुप्रत्यये कृते सति करः। करः इत्युक्ते विक्षेपकरणं, फैलाना, अयम् अर्थः भवति विक्षेपीकरणं करः। अन्य अपि अर्थः अत्र करः इत्युक्ते भवति हस्तः, हस्तार्थः वर्तते। वर्षोपलम् इत्युक्ते वर्षाकाले हिमपातः भवति, तस्यापि किं नाम वर्तते? करः। करकं, करकम् इत्युक्ते हिमः, बरफ्, अयम् अर्थः। रश्मौ इत्युक्ते सूर्यस्य किरणानि यानि, तस्यापि नाम वर्तते करः। तथा च गजस्य यः शुण्डा वर्तते, सोण्ड्, तस्यापि नाम वर्तते करः। बहुषु अर्थेषु शब्दः प्रयुज्यते अयम्। त्रयः अर्थः अमरकोशे दत्तः। बलि हस्त अंशयः, अंशवः। अंशु इत्युक्ते किरण। हस्तशब्दस्य अर्थः तु भवति अस्माकं भुजा, हाथ। बलि, बलि इत्युक्ते न कर देना। कर, राज्ञे वयं किं दद्मः? करं दद्मः। करम् इत्युक्ते शुल्कं, यत् विद्युत् शुल्कं, जलशुल्कम्, अन्यत् भूमिशुल्कं, तत्सर्वं वयं पूरयामः न वा, सर्वकाराय यच्छामः, तद् वर्तते करदानं। कर, तस्य नाम वर्तते कर। श्रुतं न वा अयं शब्दः? कर देते थे वो, कर देना। कर इत्युक्ते शुल्कं, तस्मिन् अर्थे भवति अयं प्रत्ययः करः अभवत्। अत्र एषापि शङ्का भवति, एरच् सूत्रेण अच् प्रत्ययः विहितः, रीदोरप् सूत्रेण अप् प्रत्ययः विहितः। उभयोः प्रत्ययोः अकारः अवशिष्यते, कार्याणि अपि समानानि एव। अप् प्रत्यये परे सति गुणः भवति, अच् प्रत्यये परे सत्यपि गुणः भवति। भवतु घञ् प्रत्यये तु भिन्नः वर्तते, तत्र वृद्धिर्भवति। किन्तु अच् प्रत्यये अप् प्रत्यये च भेदः न वर्तते चेत् अयम् अपरः प्रत्ययः किमर्थं विहितः पाणिनि महर्षिणा
ज्ञातम् एतत् जी प्रश्नः मम कः वर्तते आम् अपरः स्थूल प्रत्ययः समास किमर्थं विहितः हम्म, इति शङ्कायां वस्तुदृष्ट्या तस्य तावत् विशेषप्रयोजनं नास्ति किन्तु स्वरप्रयोजनं सुप्पितौ अनुदात्तौ यदि प्रत्यये पित् वर्तते तर्हि तत्र प्रकृतिः अनुदात्तः भवति यदि चित् वर्तते तर्हि अन्तोदात्तः भवति प्रकृतिः न प्रत्यय एव पित् प्रत्ययः अनुदात्तः वर्तते चित् प्रत्ययः अन्तोदात्तः वर्तते इति तत्र स्वरभेदः सम्प्रति स्वरभेदस्य वा स्वराणां नास्ति किमपि प्रयोजनं वयं न किमपि जानीमः स्वरविषये अतः वस्तुदृष्ट्या अच प्रत्ययः भवतु अप्रत्ययः वा भवतु अत्र न कोऽपि विशेषः भेदः वर्तते तस्मिन् काले आसीत् स्वरस्य महिमा तेन अत्र भिन्नः भिन्नः प्रत्ययः विहितः पाणिनिना महर्षिणा करः तदनन्तरं ग्रीनिगरणे धातोः जी घञ् प्रत्यय अपप्रत्यये कृते सति किं भवति गरः गरः। गरः इत्युक्ते निगरणं निगलना जी गरः तदनन्तरं गरः शब्दस्य अर्थः विषः अपि भवति सगरः गरेण सह वर्तते इति सगरः सगरः तस्यापत्यं सागरः सागरः वर्तते सागरः अयं सगरस्यापत्यं वर्तते विषेण सह यः जातः सः सगरः अस्य पिता अयमस्ति तस्यापत्यं सागरः यवः यु मिश्रणयोः अस्मात् धातोः अपप्रत्यये कृते सति यु उकारान्तः धातुर्वर्तते अपप्रत्यये कृते सति गुणः भवति अवादेशश्च भवति रूपं सिद्ध्यति यवः यवः इत्युक्ते धान्य मिलाना विभक्तीकरणम् अथवा एकत्रीकरणं यु मिश्रणं मिश्रणयोः अमिश्रणम् उभयः अपि मिश्रणयोः उभयार्थः भवति यवः तदनन्तरं लुञ् छेदने धातोः लवः इत्युक्ते कर्तनं लुञ् छेदने छेदनं स्तवः स्तवनं स्तुतिः जी ष्टुञ् धातोः अपप्रत्यये कृते सति स्तवः स्तवः स्तुतिः स्तोत्रं स्तूयते अनेन इति स्तवः स्तवः अथवा स्तुतिर् स्तोत्रं भावार्थे करोतु करणार्थे वा करोतु जी वा स्तूयते इति स्तवः यस्य स्तुतिः क्रियते सः अपि भवति स्तवः स्तवः स्तुति प्रशंसा विषयः भगवान् स्तवः वर्तते इत्युक्ते भगवान् स्तुति विषयः वर्तते भगवतः स्तवः क्रियते इत्युक्ते भगवतः स्तुतिः क्रियते न वा स्तोत्रम् अस्मिन् अर्थे अपि भवति स्तवः इत्युक्ते प्रशंसा साधनं येन वयं भगवतः प्रशंसां कुर्मः तद्यत् स्तोत्रं तद्भवति स्तवः भीष्मस्तवराज इति न वर्तते भीष्मस्य स्तवं भीष्मस्तवं स्तवं नास्ति तत् स्तवानां राजा वर्तते अतः भीष्मस्तवराज इति उच्यते अग्रे वर्तते पुञ् पवने धातोः अपप्रत्यये कृते सति भवति पवः पवः पवित्रकरणं पवित्रीकरणं भवति पवः घञर्थे कविधानं वार्तिकं वर्तते घञर्थे कविधानं घञर्थे सप्तमी विभक्ते एकवचनं कविधानं प्रथमा विभक्ते एकवचनं घञ् प्रत्ययस्य अर्थे क प्रत्ययः विधातव्यः क प्रत्ययस्य विधानं कर्तव्यम् इति वार्तिकाराः वदन्ति प्र उपसर्गपूर्वकात् स्था धातोः प्रकृतेन वार्तिकेन घञार्थे कः प्रत्ययः भवति क प्रत्ययः भवति क प्रत्यये कृते सति प्रस्था अग्रे क प्रत्ययः क प्रत्ययस्य अकार अवशिष्यते क प्रत्यय कित् वर्तते तेन आतो लोप इति च इत्यनेन सूत्रेण स्था धातोः आकारस्य लोपः भवति प्रस्थ क प्रत्ययस्य आकारं मेलयित्वा भवति प्रस्थः प्रथमा विभक्तौ एकवचने प्रस्थः इति भवति प्रकर्षेण स्थितिः प्रस्थः अथवा प्रस्थः एकः मापकविशेषः वर्तते प्रस्थः द्रोणः प्रस्थः इति तत्र भिन्नानि भिन्नानि मापकानि पुरातनकाले भवन्ति स्म धान्यानां मानाय मापनाय वा अन्येषामपि पदार्थानां मापनाय प्रस्थः तदनन्तरं वि उपसर्गपूर्वकात् हन् धातोः क प्रत्यये कृते सति विहन् क इति अलौकिक विग्रहः तदनन्तरं किं भवति क प्रत्यये कित् वर्तते अजादिर्वर्तते
तस्मिन् प्रत्यये परे सति हन धातोः उपधाभूतस्य अकारस्य लोपः भवति। गम हन जन घन घसां लोप कीन्त्यनगि सूत्रेण उपधाभूतस्य अकारस्य लोपे सति हकारः नकारश्च उभौ सन्निकटौ वर्तते सम्प्रति। अतः तत्र किं भवति? हो हन्तिर्निन्नेषु हो हन्तिर्निन्नेषु सूत्रेण हकारस्य स्थाने कुत्वं भवति। घकारादेशः भवति घ्न इति जातं। विघ्न मतलब विघ्न क शब्द इति प्रत्ययं मेलयित्वा भवति विघ्न। सुप्रत्यय कृते सति विघ्नः वि उपसर्गपूर्वकात् हन धातुः क प्रत्यय कृते सति शब्दः निष्पद्यते विघ्नः। विहननं विघ्नः विघातः प्रतिबन्धः बाधा इति पर्यायवाचिनः शब्दाः सन्ति विघ्नः इति। विघ्नः निष्पन्नः शब्दः अन्तरायः प्रतिबन्धः बाधकः अयं भवति विघ्नशब्दस्य अर्थः। अत्रैव वयं तिष्ठामः विरमामः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः।